അവതരിപ്പിക്കുന്ന ആറാമത് നാരായണീത്സവത്തിലോട്ട് ഏവർക്കും സ്വാഗതം ദശകം മുപ്പത്തിയേഴ് കൃഷ്ണാവതാര പ്രസ്താവം ഓം നമോ ഭഗവതേ ഓം നമോ ഭഗവതേ നാരായ हरे नुपुर धैवासुरे सङ्करे त्वत्कृत्ता अपि कर्म एतेन यादाकतिम् तेषा भूतलजन्मनाम् दिदि भारेण धूरार्धित भूमिप्राप्पविरिञ्च देवै हा हा दुर्जन भूरिभारमतिताम् पाहो निधौ पातु का एताम् पालय हन्त मे विवशताम् सम्पृच्छ देवानिम इत्यादिप्रचुरप्रलाभविवशा आलोक्य देवानावदनानि वीक्ष्य परितो ध्यौ भवन्तं हरे ऊचेचाम्बुजभूरमुनै सुर सत्यं धरित्र्या वचो नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपती सर्वे शर्वपुरःसरा गत्वा वारिधिं नत्वा तं स्तु महेजवादि ययुसागम् ते मुग्धानि दुग्दजलदे दुग्धजलदे तीरम् गदा सङ्कता तावत् त्वद्वाच हृदये निशम्य सकला आनन्दयानुचिव नाख्यादा परमात्मना स्वयमहम् वाक्यं तदा कर्ण्यता जाने धीनदशामहं दशामहं दिविशधा भूमेश भीमरि तत्क्षेपाय यादवकुले सोहं समग्रात्मना धेवा वृष्णिकले भवन्दतुलया धेवाङ्गनाश्चावनौ मल्सेवार्तमिदि त्वयिदवचनम् पादो जग्रूरुजिवान् श्रुत्वा कर्णरसायनं तव वच सर्वेषु निर्वापिता स्वादेष्वी शगदेषु पीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सानिध्य पुण्योत्तरे धन्याम् देवगनन्दनामुदवः द्राजा सशूरात्म च उद्वाहावसिदे सहजा कंसो अदः सम्मानयन् एतौ सुदतया गदा पदिरते व्योमोधया त्वद्गिरा अस्या स्वामधिमाष्टमसुतो हन्ते सन्द्रासात्स तु हन्दु मन्दि गन्वीं कृपाणी मध गृह्णा निश्चिगरेषु तां शौरे शिरं सान्त्वनैर् नो मुञ्जन् पुनरात्मजार्पण प्रीदो प्रीतो अदायतो गृहा आद्यम् त्वत्सहजम् तदा अर्पितमपि स्नेहेन न नाहनसौ दुष्टा देवपुष्टकरुणा दुष्टा हि तावत् मनसैव प्रोचे स भोजेश्वरम्

मी ते माधवरोहिणीं त्वमिवो सच्चित्सुगैगात्मका देवाक्या षडरं विवेशिधा विभो संस्तूय मासुरै सा त्वम् कृष्णविदूय रोगपडलिं भक्तिं परां देहि मे